ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र एकविंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् एकविंशे पाठे सर्वादौ अस्माभिः सम्प्रसारणविधायकं सूत्रं पठितं प्रतेश्च। प्रतिपूर्वस्य श्यः सम्प्रसारणं स्यात् निष्ठायाम् इति अस्य सूत्रस्य अर्थः दृष्टः। प्रतिशीनः इति तत्र उदाहरणं साधितं। ततः विभाषाभ्यवपूर्वस्य इति सूत्रं पठितं। श्यसम्प्रसारणं वा स्यात् इत्युक्तं तत्र अभिश्यानम् अभिशीनं घृतम् अवश्यानम् अवशीनो वृश्चिकः इति उदाहरणद्वयं पठितं। तत्रोक्तं यत् एषा व्यवस्थितविभाषा भवति, तेनेह न समवश्यानः अत्र सम्प्रसारणमेव न भवति इत्युक्तं। ततः अञ्चोनपादाने इति निष्ठानत्वस्य प्रकरणस्य इदं सूत्रं पठितम्। अञ्चः निष्ठा तस्य नः स्यात् न तु अपादाने इति तत्र सूत्रार्थः दृष्टः। तत्र यस्य विभाषा इति सूत्रम् अग्रे पठितं। यस्य क्वचित् विभाषा इडविहितः ततः निष्ठायाः इण् न स्यात् इति सूत्रस्य अर्थः दृष्टः। अञ्चु धातोः तु उदितो वा इति क्त्वायां वेट्त्वात् अत्र यस्य विभाषा इत्यस्य प्रवृत्तिः भवत्येव अत्र नाम क्तप्रत्यये परतः, अतः समक्नः इति प्रयोगः तत्र साधितः। ततः अनपादाने इति कुतः उच्यते? उदक्तम् उदकं कूपात् इत्यादिषु अपादानसमभिव्याहारे सत्यपि नत्वं यथा न स्यात् तदर्थमुच्यते अञ्चोनपादाने इत्यत्र अनपादाने इति। ततः व्रश्चधातोः विषये विशेषः उक्तः। नत्वस्य असिद्धत्वात् व्रश्च इति षत्वे प्राप्ते निष्ठादेशः षत्वस्वरप्रत्ययेड्विधिषु सिद्धो वाच्यः इति वार्तिकम् अग्रिमम् अस्माभिः पठितम्। वृक्णः वृक्णवान् इति उदाहरणद्वयं च साधितम्। ततः परिस्कन्धशब्दे षत्वाभावः निपातितः यस्मिन् सूत्रे तत्सूत्रम् अग्रे अस्माभिः पठितम्। परिस्कन्धः प्राच्यभरतेषु इति तत्रोक्तं पूर्वेण मूर्धन्ये प्राप्ते तदभावो निपात्यते इति। परिस्कन्धः नाम परेश्च इत्यनेन तत्र दलकृत्यं प्राच्ये किम् इति पृष्टम् इति चेत् प्राच्यति किम् इति चेत् परिस्कन्धः तत्र तु षत्वं भवत्येव। ततः परेश्च इत्यनेन तत्र षत्वविकल्पः भवति इति मूले अपि उक्तम्। ततः प्रतिस्तब्धनिस्तब्धौ च इति सूत्रं पठितम्। अत्र स्तम्भेः इत्यनेन सूत्रेण षत्वस्य प्राप्तौ प्रति नि अनयोः द्वयोः उपसर्गयोः सतोः षत्वाभावनिपातनम् एतेन सूत्रेण कृतम्। अत्र षत्वं न स्यात् इति उक्तं तत्र मूले। ततः दिवो विजिगीषायाम् इति अग्रिमं सूत्रं पठितम्। दिवः निष्ठा तस्य नः स्यात् अविजिगीषायाम् इति सूत्रस्य अर्थः दृष्टः। द्यूनः इति उदाहरणं साधितं। छोषूडनुनासिके च इत्यनेन ऊठादिकं कृत्वा। ततः अग्रे उक्तं विजिगीषायां तु द्यूतम् इति भवति। ततः
अवाते अर्थे निर्वाणशब्दः निपातितः निर्वाणो वाते इत्यनेन सूत्रेण। तत्र निःपूर्वात् वातेः निष्ठा तस्य नत्वं स्यात् वातश्चेत् कर्ता न इति पठितम्। इति सूत्रार्थः उक्तः मूले। तत्र उदाहरणं निर्वाणः अग्निः निर्वाणः मुनिः इति द्वयम् उदाहरणं दृष्टम् अस्माभिः एकेनैव वाक्येन। वाते तु निर्वातो वातः इति प्रत्युदाहरणमपि चर्चितम्। ततः शुषः कः इति सूत्रं पठितं। निष्ठा तस्य कत्वं भवति, शुष्कः इति सिद्ध्यति। पचोवः इति सूत्रं पठितं। निष्ठा तस्य वकारादेशः भवति पचधातोः परतः विद्यमानस्य। पक्वः इति उदाहरणं सिद्धं भवति। क्तवतु चेत् पक्ववान्, शुष्धातोः क्तवतु चेत् शुष्कवान्। क्षायोमः इत्यत्र क्तप्रत्ययस्य तकारस्य मकारादेशः भवति क्षामः इति च उदाहरणं साधितम्। क्तवतु प्रत्ययपरतः चेत् क्षामवान्। इमानि सूत्राणि पठितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। निर्वाणोऽग्निर्मुनिर्वेति नष्ट उपरत इति क्रमेणार्थः गत्यर्थः कर्मक इत्यादिना कर्तरिक्तः निर्वातो वात इति। अत्र वातस्य कर्तृत्वान्नत्वन्नेरिभावः। निर्वाणो दीपो वातेन इत्यत्र तु वातस्य करणत्वेन विवक्षितत्वात् कर्तृत्वाभावात् नत्वन्निर्वाह्यं भावे तु निर्वातं वातेन। शुषः कः निष्ठात इति। शुषः परस्य निष्ठा तस्य कस्यादिति फलितं। पचोवः पचेः परस्य निष्ठा तस्य वस्यादित्यर्थः। पक्व इति वत्वस्य सिद्धत्वात् कुत्वं क्षायोमः क्षयि क्षये इत्यस्मात् परस्य निष्ठा तस्य मह स्यादित्यर्थः। क्षाम इति आदेचः इत्यात्वं गत्यर्थः क्रमक इति कर्तरिक्तः क्षीण इत्यर्थः। अन्तर्भावजानेऽर्थत्वे क्षपित इत्यर्थः इति एतावत्पर्यन्तः च व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे पूर्वकृदन्तप्रकरणस्य एकविंशः पाठः प्रवृत्तः अभूत्। अधुना तावत् पूर्वकृदन्तप्रकरणस्यास्य तत्र अग्रिमः 12 पाठः आरब्धः भवति। अस्मिन् 12 पाठे अग्रिमं सूत्रम् अस्माभिः अधुना पठनीयं वर्तते। मूले व्याख्यायाञ्च सूत्रं दृश्यते स्त्यः प्रपूर्वस्य इति। सम्यक्। तत्र स्त्यः इति स्त्यै इति धातोः कृतात्वस्य पञ्चमीविभक्तेः एकवचनम् अस्ति। प्रपूर्वस्य इति षष्ठ्यन्तं षष्ठीविभक्तेः एकवचनान्तम्। प्रः पूर्वः यस्मात् सः प्रपूर्वः तस्य प्रपूर्वस्य इति एवं प्रकृते अवगन्तव्यं, विग्रहः अवगन्तव्यः। इदं सूत्रं वयं पश्यन्तः स्मः, षष्ठं सूत्रं वर्तते। अपि च सम्प्रसारणविधायकम् इदं सूत्रं भवति। तत्र व्याख्याता कथयति स्त्यै इत्यस्य कृतात्वस्य स्त्येति षष्ठ्यन्तम्। अस्तु, तदुक्तमेव। श्यङः सम्प्रसारणम् एवं खलु, इत्यतः सम्प्रसारणम् इति। तत्र समग्रं सूत्रं तदेवं भवति। श्यङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे
सम्यक् ततः सम्प्रसारणम् इत्यनेन वर्तते। अग्रे कथ्यते स्फाय स्फी इत्यतः निष्ठायाम् इति चानुवर्तते। निष्ठायम् इति जातमस्ति, तत् परिष्करणीयं, निष्ठायाम् इति तत्र लेखनीयम्। अस्तु, स्फाय स्फी निष्ठायाम् इति तु साक्षात् अव्यवहितं प्राक्तनमेव सूत्रं भवति। तदाह प्रादित्यादि एवं खलु। तत्र सूत्रार्थः द्रष्टव्यः। मूले प्रात् स्त्यः सम्प्रसारणं स्यात् निष्ठायां, नाम प्र इति उपसर्गात् परतः स्त्यै धातुः अपेक्षितः, ततः अपि परतः क्तप्रत्ययः अपेक्षितः, तदा सम्प्रसारणं भवति। लक्ष्यमस्ति प्रस्तीमः, प्रस्तीतः, एतल्लक्ष्यद्वयमस्ति, तत् साधयिष्यते। परन्तु सम्प्रसारणमादौ अत्र ज्ञेयमिति कृत्वा इदं सूत्रमादौ पठितं। व्याख्यातः सम्प्रसारणे पूर्वरूपे हलः इति दीर्घे प्रस्तीत इति स्थिते अग्रिमं सूत्रम् अत्र आरभ्यते। मूले व्याख्यायाञ्च सूत्रं दृश्यते प्रस्त्योऽन्यतरस्याम् इति। तत्र प्रस्त्यः इति पञ्चम्यन्तं पदं भवति। अन्यतरस्यामिति सप्तमी विभक्ति प्रतिरूपकम् अव्ययं विकल्पार्थकं। सम्यक् व्याख्याता अपि कथयन्नस्ति प्रस्त्यति पञ्चमी। प्रकृते रदाभ्यां निष्ठातो नः पूर्वस्य चितः इत्यतः निष्ठातः इति अनुवर्तते। अन्यतरस्याम् इत्यनेन विकल्पः ज्ञायते इति वयं जानीमः। व्याख्याता कथयति प्रपूर्वात् स्त्यै धातोरित्यर्थः। निष्ठा तस्य म इति शेषः। मः वा स्यात् क्षायो मः इत्यतः तदनुवृत्तेरिति भावः। एवं खलु। क्व प्रस्त्योऽन्यतरस्याम् इत्यत्र इति भावः। समीचीनम्। अस्तु, प्रस्तीमः व्याख्यातः कथयति सङ्घीभूत इत्यर्थः। तद्धातोः अर्थात् अयमर्थः लभ्यते, सङ्घीभूतः इत्यर्थः। समीचीनं। विकल्पेन खलु इदं मत्वम्, अतः यस्मिन् पक्षे निष्ठा तस्य मत्वं न भवति तस्मिन् पक्षे प्रस्तीतः इति च उदाहरणान्तरं तत्र भवति। सम्यक्। ततः अग्रे दलकृत्यम् उपस्थाप्यते। प्रात् किं स्त्यानः, एवं खलु। अत्र तु प्र उपसर्गः नास्ति इति कृत्वा सम्प्रसारणं न भवति। केन? स्त्यः प्रपूर्वस्य इत्यनेन इति भावः। एवं खलु। अपि च निष्ठा तकारस्य नत्वं च भवति। अपि च प्रस्त्योऽन्यतरस्याम् इत्यत्र प्र उपसर्गः अपि अपेक्षितः। यथा सूत्रे एव अस्ति प्रस्त्यः इति, स्त्यः इति नोक्तं, प्रस्त्यः, तदपि अत्र बुद्धौ स्थापनीयं। नत्वं तु न प्रत्युदाहरणे स्त्यानः इत्यत्र नत्वं तु संयोगादेरातो धातोर्यण्वतः, एवं खलु। तेन नत्वम् अवगन्तव्यं। प्र उपसर्गपूर्वकस्यैव मत्वविकल्पः। समीचीनम्। इति एतावान् विशेषः प्रस्त्योऽन्यतरस्याम् इति इत्यत्र स्त्यः प्रपूर्वस्य इत्यत्र च भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः। अग्रिमं सूत्रं भवति आम्
व्याख्याता इङ्गितं करोति अनुपसर्गात्। मूले पश्यामश्चेत् अनुपसर्गात् फुल्लक्षीबकृशोल्लाघाः इत्येवं दृश्यते सूत्रम्। प्रस्त्योन्यद्रस्याम् इति सूत्रसमनन्तरमेव साक्षात् इदं सूत्रं दृश्यते। तत्र अनुपसर्गात् इति पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं भवति। फुल्लक्षीबकृशोल्लाघाः इदं तु प्रथमान्तं भवति। फुल्लश्च क्षीबश्च कृशश्च उल्लाघश्च फुल्लक्षीबकृशोल्लाघाः। व्याख्याता कथयति एते निपात्यन्ते उपसर्गात् पराः न चेदित्यर्थः। एवं खलु। उपसर्गात् परः अनुपसर्गादित्युक्तम्। उपसर्गात् पराः न इमे भवन्ति चेत् एते शब्दाः निपात्यन्ते। तर्हि फुल्ल इत्यत्र किं निपातितं? व्याख्याता कथयति लत्वमिति। मूले पश्यन्तु ञिफला, ञिफला इति धातुः। ञिफला विशरणे वा इति पूर्वं पठितः खलु धातुः, आदितधातुः। कथयति फुल्लः, फलधातोः क्तप्रत्ययः। कथयति निष्ठा तस्य लत्वं निपात्यते। सम्यक्। व्याख्याता कथयति आदितश्च इति इडभावः, तिच इत्युक्तं च सिद्धम् इति भावः। एवं खलु। तिच इति सूत्रम् अस्माभिः पठनीयमस्ति। अत्रैव एकं सूत्रम् अग्रिमं पठित्वा तदनन्तरम् इदं सूत्रं पठिष्यते। तरफलो रत उत्वा उत्स्यात् तादौ किति। सम्यक्। तदेव व्याख्यातरूपं तिच इत्युक्तं च सिद्धमिति भावः। अग्रे कथयति फलनिष्पत्तौ इत्यस्य तु नात्र ग्रहणं। फलनिष्पत्तौ इति धातुः अत्र न गृह्यते। कुतः? इडभावस्यापि निपात्यत्वापत्तेः। नाम सः यदि गृहीतः धातुः तर्हि इडभावस्यापि निपातनमत्र वक्तव्यम्। अतः अनिटमेव स्वीकुर्याम इति। आदितश्च इत्यनेन इडभावः यः वर्तते तमेव अत्र स्वीकुर्याम् इति कथयन्नस्ति व्याख्याता। विशेषस्तु इतोपि चिन्तनीयम्। अग्रे कथयति ननु क्तवतु प्रत्यये फुल्लवान् इति कथम्? क्तवतु प्रत्यये क्तस्य अनर्थकत्वेन फुल्लशब्देन अग्रहणात्, नाम तदस्ति खलु किम् अर्थवदग्रहणेन अनर्थकस्य। तर्हि प्रकृते फुल् इति क्तान्तस्य अर्थवत्वं वा न वा? फुल्लवान् इति एतस्य शब्दस्य एकदेशः अनर्थकः अत्र स्वीकर्तुं न शक्यते खलु। अर्थवदग्रहणेन अनर्थकस्य ग्रहणम् इति समीचीनं कथयति। पुनः पठामि पङ्क्तिं। क्तवतु प्रत्यये क्तस्य अनर्थकत्वेन फुल्लशब्देन अग्रहणादित्र आह क्तवत्वेकदेशस्यापि इति। मूले पश्यन्तु क्तवत्वेकदेशस्यापि इदं निपातमिष्यते, इदं निपातनमिष्यते फुल्लवान्। एवं खलु। परन्तु तदिदं वार्तिकं वा किं वा इति तु द्रष्टव्यं। नाम भाष्यम् अत्र द्रष्टव्यं भवेत्। किं भाष्ये इत्थम् अनुमतं वर्तते वा? तत्र भाष्यं पश्यामश्चेत् तत्र तु उत्फुल्लः संफुल्लः एतादृशः विचारः तत्र अस्मिन् सूत्रे तु न दृश्यते। अन्यत्र तु द्रष्टव्यम्। अथवा इदं वार्तिकं वा किं वा इति द्रष्टव्यम्। अथवा काशिकातः इदम् उद्धृतं वा इत्यपि द्रष्टव्यं। प्रयोगमनुसृत्य तत् सत्यं, प्रयोगः तथा दृश्यते, अतः निपातनमिष्यते इति उक्तं। परन्तु वचने प्रमाणं किम्? एवं खलु। अस्तु, सद्यः इति कौमुदी इत्येव भवतु। भाष्यं सम्यक्तया द्रष्टव्यम् अत्र भवतु। नाम फुल्लवान् इति उक्तं। ततः द्वितीयशब्दः
फुल् इति एकः शब्दः, द्वितीयशब्दः क्षीब इति, एवं खलु। व्याख्याता कथयति क्षीबादिष्विति, मूले उक्तं खलु। क्षीबादिषु तु क्तप्रत्ययस्यैव तलोपः। व्याख्याता क्षीबकृशोल्लाघेषु वा न वा, क्षीब कृश अपि च उल्लाघः, येषु तु क्तप्रत्ययस्य एव लोपः, न क्तप्रत्ययस्य एव तलोपः, न क्तप्रत्ययस्य तकारस्य लोपः निपात्यते इति भावः, वा न वा। क्तप्रत्ययस्यैवेति कथ्यते, न तु क्तवत्वेकदेशस्यापि इत्यर्थः, अनर्थकत्वादिति भावः। न क्तवतु विषये अयं लोपः न निपात्यते, कथ्यते तस्येति तलोपस्य इत्यर्थः मूले। तस्य असिद्धत्वात्, तस्य अर्थात् तलोपस्य असिद्धत्वात् प्राप्तस्य इटः अभावश्च निपात्यते। अतः इडागमः अपि अत्र न भवति। क्षीबो मत्तः, क्षीबेः क्तः तलोपः, क्षीबत्ता, एवं खलु। धातुः क्षीब इति बकारान्तः, क्तप्रत्ययतकारस्य लोपः कृतः चेत् किम् अवशिष्यते, अकारः अवशिष्यते। क्षीब अक्षीब, इडभावश्च, इडागमः अपि न भवति। क्षीब इति च रूपं तत्र सिद्धं भवति। तत्र क्षीबमदे भ्वादिगणे अयं धातुः पठ्यते। कृशस्तनुः इति अग्रे पठ्यते। शब्दः अयं निपातितः अस्ति। तत्र कृशतनूकरणे दैवादिकः धातुः भवति। कृशेः क्तः इडभावश्च, तर्हि कृशः क्षीबः क्तप्रत्ययान्तता अत्र भवति। क्तप्रत्ययः नास्ति इति न विस्मर्तव्यम्। उल्लाघो नीरोगः इति कथयति, लाघेः क्तः तलोपश्च, तलोपः इडभावश्च। सम्यक्। अत्र मत्तादिरेव अर्थः निपातनबलात्, अर्थः मत्तादिरेव ग्राह्यः इति भावः। नाम यः अर्थः मूले उक्तः, क्षीबः नाम मत्तः एव, कृशः नाम तनुरेव कृशः, नीरोगः उल्लाघः, निपातनबलात् एतेव अर्थाः अत्र ग्राह्याः। अर्थचर्चा यद्यपि मूलसूत्रं दृष्ट्वा कथं निर्णीता इति तु द्रष्टव्यं, भाष्यादिकम् अत्र द्रष्टव्यम्। अग्रे कथयति व्याख्याता, अनुपसर्गात् किमिति, मूले उक्तवान् खलु। अनुपसर्गात् किमर्थमुच्यते, अनुपसर्गात् फुल्लक्षीब इत्यत्र इति एतत् किमर्थमुच्यते, प्रफुल्लतः, प्रक्षीबितः, प्रकृशितः, प्रकृशितः, प्रोल्लाघितः इत्यादीनि प्रत्युदाहरणानि साधनीयानि, परन्तु ततः पूर्वं सूत्रद्वयम् अत्र पठनीयं वर्तते। प्रत्युदाहरणसिद्ध्यर्थमपि अत्र सूत्रद्वयम् अस्माभिः पठनीयं वर्तते, एवं खलु। अतः तत्र व्याख्याता कथयति, अत्र प्रफुल्त इति प्रत्युदाहरणं विवक्षन् तत्र विशेषमाह सूत्रमस्ति। आदितश्च मूले व्याख्यायाञ्च, एतेन धातूनाम् आदित्करणस्यापि प्रयोजनं स्फुटमत्र भविष्यति। यद्यपि यत्र यत्र आदिधातुः पठितः अस्माभिः तिङन्ते, तत्र तत्र व्याख्यात्रा अपठितमपि प्रयोजनं स्फुटीकृतं, नाम आदितकरणं तु आदितश्च इत्येतदर्थं। सूत्रे द्वे पदे भवतः आदितः पञ्चमी विभक्तेः एकवचनान्तम् इदं भवति, च इति अव्ययपदं भवति,
शीदितो निष्ठायाम् इत्यतः निष्ठायाम् इत्यनुवर्तते नेटि इति च अनुवर्तते। एवं खलु तत्र सूत्रमिदं साप्तमिकं भवति, सप्तमाध्यायस्थं भवति। नेड् वशीकृति किं कथयति नेटि इति वा व्याख्यात्र किमुच्यमानमस्ति आदितश्च निष्ठाया इण न स्यात् एवं खलु तर्हि शीदितो निष्ठायाम् इत्यतः निष्ठायाम् इति तु अनुवृत्तं नेड् वशीकृति इत्यतः नेट् इति च अनुवर्तते इति भावः। अस्तु नाम इट् न इति अतएव सूत्रार्थः व्याख्यात्रापि उच्यमानः अस्ति निष्ठाया इण न स्यादिति। मूले पश्यन्तु आकारेतः निष्ठायाः नाम आकारेत् यः धातुः अर्थात् आकारान्तः यः धातुः वर्तते ततः परतः निष्ठाप्रत्ययः यः वर्तते तस्य इडागमः न भवति। आर्धातुकस्य इडबलादेः तेन न प्राप्तः यः इडागमः सः अत्र न भवति इति भावः। तदेव शीदितः इति निष्ठायाम् इति नेड् वशीकृत्य नेड् इति अनुवर्तितो भावः। अस्तु तर्हि उदाहरणं युगपदग्रे वक्ष्यते। ततः पूर्वं सूत्रान्तरमुच्यमानं वर्तते। मूले व्याख्यानं च सूत्रमस्ति तिच। इदं तु सूत्रं सप्तमाध्यायस्य चतुर्थपादस्थं वर्तते। इतः पूर्वम् उत्परस्यातः ततः पूर्वं चरफलोश्च व्याख्यातः कथयति चरफलोश्च इति सूत्रानुवृत्तिं मत्वा आह चरफलोरिति तीति सप्तम्यन्तं वर्तते च इति अव्ययपदं भवति। मूले पश्यन्तु कः सूत्रार्थः उक्तः चरफलोः अतः उत् स्यात् चरधातुः फलधातुः च यः वर्तते तस्य यः अकारः तस्य उदादेशः भवति तादौ किति। एवं किल तादौ किति इत्युच्यते खलु व्याख्यातः कथयति उत् स्यादिति उत्परस्यातः इत्यतस्तदनुवृत्तेरिति भावः किति इति दीर्घ इणः किति वानवः। इदं सूत्रम् अस्मिन्नेव पादे अस्ति परन्तु बहु पूर्वमस्ति क्षन्तव्यः ऊनसप्ततितमं सूत्रं वर्तते। अतः व्याख्यातः कथयति दीर्घिणः किति इत्यतः मण्डूकप्लुत्या तदनुवर्तते इति भावः। व्याख्यातः कथयति वस्तुतस्तु कितीत्यनुवृत्तिर्निर्मूला निष्फला च नाम प्रयोजनं नास्ति। कुतः तयोः सेट्कत्वेन निष्ठां विना तकारादिप्रत्ययाभावात् इति सूत्रस्य अर्थः ज्ञातः। उदाहरणं पश्यामः। कथं तर्हि इति तत्र सूत्रार्थः तत् आदौ उदाहरणं पश्यामः। कथं तर्हि इति तु अग्रिमः विचारः। आदितः धातोः फुल् ञिफला इत्येतस्य प्रफुल् ता इडागमः प्राप्तः परन्तु आदितश्च इत्यनेन इडागमनिषेधः अतः प्रफुल्तः इति रूपं भवति। तत् प्रक्षीबितः अत्र प्रावसरपूर्वकतया क्षीबधातोः क्तप्रत्यये परतः तत्र इडागमः भवति प्रक्षीबितः नाम प्रक्षीबितः इत्येतस्य सम्बन्धः आदितश्च इत्यनेन सह नास्ति परन्तु अनुपसर्गात् फुल्लक्षीबकृशोल्लाघः इत्येतस्य प्रत्युदाहरणचर्चा खलु अस्माभिः क्रियमाणा वर्तते। अतः प्रक्षीबितः इति अत्र इडागमः भवति। निपातिते तु तत्र क्षीब इत्यत्र इडागमाभावः दृष्टः। कृशधातोः इडागमः भवति प्रकृशितः इति भवति। सम्यक्। ततश्च प्रोल्लाघितः अत्र लाघेः
क्तप्रत्ययपरतः इडागमः भवति। सूत्रे तु इडागमाभावः आसीत्, प्रोल्लाघः उल्लाघाः इति। अत्र उपसर्गः अस्ति इति कृत्वा प्रोल्लाघितः इति इडागमः श्रूयते इति भावः। एवं खलु इति अयं कश्चन विशेषः। परन्तु एतावता अस्माभिः तिच चरफलोश्च अतः उत् स्यात् सत्यम्। अस्य उदाहरणं किं भवति? प्रफुल्लः इति। अतः प्रफुल्लः इत्यत्र आदितश्च इत्यपि प्रवर्तते, तिच इत्यपि प्रवर्तते। सम्यक्। यतः फला इति धातुः अस्ति खलु, तस्य धातोः फल् इति अवशिष्यते। फल्ता इडभावः नाम इटः अभावस्तु आदितश्च इत्यनेन सूत्रेण, तिच इत्यनेन सूत्रेण फल अतः उत्वं नाम चरफलोः अतः उत्वं। चरधातुः तु अत्र नास्ति, तस्य विशेषः पूर्वं दृष्टः अथवा अग्रे अवलोक्येत। प्रकृते तु फलधातोः सन्दर्भः अस्ति इति कृत्वा तस्य यः अकारः वर्तते, फकारोत्तरवर्ति अकारः, तस्य उदादेशः भवति। अतः प्रफुल्लः विभक्तिकार्ये कृते प्रफुल्लः इति सिद्ध्यति। प्रक्षीवितः, प्रकृशितः, प्रोल्लाघितः इत्यादीनि तु उक्तान्येव। सम्यक्। इदानीम् अग्रे कश्चन विचारः, कथं तर्हि इति मूले द्रष्टव्यम्। कथं तर्हि लोध्रद्रुमं सानुमतः प्रफुल्लम् इति उपसर्गः दृश्यते खलु। तत्र तु उक्तम् अनुपसर्गात् फुल्लक्षीवघ्रोल्लाघः एवं खलु। व्याख्याता कथयति, प्रफुल्लम् इत्यस्य सोपसर्गत्वेन निष्ठा तस्य लत्वासम्भवात् इति भावः। लत्वं न सम्भवति खलु, कथं प्रयोगः? समाधत्ते फुल्ले इति मूले पश्यन्तु। फुल्लविकसने पचाद्यच्, फुल्लविकसने इति धातुः वर्तते। पचाद्यचि प्रौपसर्गपूर्वकतया अपि तत्र लकारद्वयश्रवणं भवत्येव, यतः मूलधातावेव लकारद्वयं वर्तते। अग्रे कथयति, ननु फुल्लेः पचाद्यचैव फुल्ल इत्यस्य सिद्धेः, फुल्ल इति निपातनं व्यर्थं क्व सूत्रे, कस्मिन्? अनुपसर्गात् फुल्ल इत्यत्र व्यर्थमित्यतः सूत्रं त्विति मूले पश्यन्तु। सूत्रं तु फुल्तादिनिवृत्त्यर्थम् खलु। तत्र फुलधातोः, फुल्ल इति न, फुलधातोः क्तप्रत्ययान्तः प्रयोगः फुल्त इति यथा न स्यात्, तदर्थं तस्य निपातनस्यापि प्रयोजनमस्ति। उपसर्गपूर्वकतया तु प्रफुल्लः इति भवितुम् अर्हति। प्रफुल्लम् इत्यत्र तु फुल्ल इति धातुरेव ग्राह्यः। अतः उपसर्गस्य सूत्रे निपातितस्य स्वकीयं प्रयोजनमस्ति, फुल्लविकसने इति धातोः स्वकीयं प्रयोजनम् अस्ति। सम्यक्। अग्रे वार्तिकमत्र पठ्यते। उत्फुल्लसंफुल्लयोरिति मूले द्रष्टव्यम्। उत्फुल्लसंफुल्लयोरुपसङ्ख्यानम् खलु। व्याख्यातः निष्ठा तस्य लत्वनिपातनम् इति शेषः सोपसर्गार्थञ्च वचनम् खलु। उद् सम् इति उपसर्गद्वयपूर्वकतया निष्ठातकारस्य लत्वं निपातनीयम्। अतः उत्फुल्ल इति शब्दः क्तान्तः, संफुल्ल इति शब्दोऽपि क्तान्तः, अनयोरपि उपसङ्ख्यानं कर्तव्यं लत्वनिपातने। फुल्ल इति तु पठितः एव मूले, उत्फुल्ल संफुल्ल इति अन्यत्र अनुपसर्गत्वमेव। अनुपसर्गत्वे सत्येव फुल्लशब्दः सिद्ध्यति इति भावः। एवं खलु इति एतद् वार्तिकगतः विशेषः भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः।
तत्र व्याख्याता अग्रिमं सूत्रं प्रति इङ्गितं करोति। नुदविदोन्द मूले पश्यामश्चेत् नुदविदोन्दत्राघ्राह्रीभ्योऽन्यतरस्याम् इति भवति सूत्रम्। तत्र सूत्रस्य पदपरिचयम् आदौ प्राप्नुमः। नुदविदोन्दत्राघ्राह्रीभ्यः इति पञ्चम्यन्तं पञ्चमी विभक्तेः बहुवचनान्तम् इदं पदं भवति। अन्यतरस्यामिति विभक्तिप्रतिरूपकम् अव्ययं भवति, सप्तमी विभक्तिप्रतिरूपकम् अव्ययम्। तत्र प्रथमस्य पदस्य विग्रहं कुर्मः। नुन्दश्च विदश्च उन्दश्च त्राश्च घ्राश्च ह्रीश्च नुन्दविदोन्दत्राघ्राह्र्यः तेभ्यः नुदविदोन्दत्राघ्राह्रिभ्यः एवं खलु। इतरेतरयोगद्वन्द्वः। रदाभ्यां निष्ठातो नः पूर्वस्य जतः इत्यतः निष्ठातः इति नः इति च अनुवर्तते। व्याख्याता कथयति एभ्यः निष्ठातस्य नो वा। एते ये धातवः अत्र पठिताः एतेभ्यः परतः निष्ठातकारः यः तस्य तकारस्य स्थाने नत्वं विकल्पेन भवति इत्यर्थः। तत्र व्याख्याता कथयति सः ह्रीधातोः विषये कथयन्नस्ति। अन्यान् आदौ पश्यामः। नुद नुत्तः नुन्नः नुत्तः नुदप्रेरण इति धातुः भवति खलु। नुद धातोः निष्ठा इत्यनेन कृतः प्रत्ययः पूर्वस्य च दः। अत्र निष्ठातकारस्यापि नत्वं भवति, धातोः यः दकारः तस्य दकारस्यापि नत्वं भवति। अतः नुन्न न नुन्न विभक्तिकारे नुन्नः यस्मिन् पक्षे न भवति तस्मिन् पक्षे तु तस्य तद्गतः तकारः तथैव तिष्ठति। क्तप्रत्ययस्य तकारः तथैव तिष्ठति। धातोः दकारस्य चर्त्वेन तकारः भवति नुत्तः इति सिद्धः भवति। ततः विन्नः वित्तः इति उदाहरणद्वयमस्ति। विदधातुः अस्ति खलु अग्रिमः। मूले कथयति विदविचारणे रौधादिक एव गृह्यते। कुतः? उन्दिना परेण साहचर्यात्। नाम उन्दिधातुः अत्र रौधादिकः गृहीतः, अतः सहचरितयोः सहचरितस्यैव ग्रहणम्। अतः रौधादिक एव अत्र विन्दधातुः गृह्यते। विन्नः वित्तः अग्रे वेत्तेस्तु विदितः। सः तु सेट्, अतः तत्र विदितः इत्येव भवति। विद्यतेर्विन्नः एवं खलु। विदधातुः चेत् तस्मात् तु नित्यतया नत्वं केन नाम विद्यते नाम दैवादिकः चेत् नित्यतया नत्वं केन इदमस्ति खलु। रदाभ्यां निष्ठातो पूर्वस्य तः इति। इदानीम् उन्दी क्लेदने इति तृतीयः धातुः दृश्यते। नुदविद उन्द अर्थात् उन्दी इति धातुः। तत्र विशेषः उच्यमानः वर्तते। उन्दी अर्थात् विशेषः उच्यते। सूत्रमस्ति अग्रे, सूत्रं द्रष्टव्यं वर्तते। व्याख्यात्रा सूत्रस्पर्शः कृतः न दृश्यते अथवा दृश्यते तर्हि ततः पूर्वं किं कथयन्नस्ति पश्यामः। ह्रीधातोः अप्राप्ते इतरेभ्यः नित्यं प्राप्ते नत्वविकल्पोऽयम् अस्तु। ह्रीधातोः अप्राप्ते इतरेभ्यः नित्यं प्राप्ते नाम उभयथा विभाषा, उभयविभाषा अस्ति एषा इति भावः। अग्रे रौधादिकिति
विद्विचारणे इत्ययमित्यर्थः वेत्ते स्थिति विदज्ञाने इत्यस्य इत्यर्थः अयं सेट् अनिट् केष्वनन्तरभावः तदाह विदिति इति अत्र निष्ठातस्य इटा व्यवधः इटा व्यवहितत्वान् नत्वन्नेति भावः विद्यतेर्विन्नेति विदसत्तायाम् इत्ययम् अनिट् रदाभ्याम् इति नित्यन्नत्वमिति भावः उन्दीति उदाहरणसूचनम् अस्तु अस्तु सर्वमुक्तवान् मया एव पूर्वं न दृष्टं भवतु तद् ह्रीधातोः मया चिन्तितं ह्रीधातोः सन्दर्भे यदा ह्रीधातुः आगमिष्यति तदा एव एतां पङ्क्तिं स्पृशामि परन्तु व्याख्यात्र सा स्पष्टता आदौ उक्ता ततः परम् इदानीं क्रमशः उक्तवान् अस्तु उन्दीति उदाहरणसूचनमिदं सूत्रं पठनीयं मूले व्याख्यायां च सूत्रं दृश्यते स्वीदितो निष्ठायाम् इत्यस्ति स्वीदितः इति पञ्चम्यन्तं भवति पञ्चमी विभक्तेः एकवचनान्तं भवति निष्ठायाम् इति सप्तम्यन्तं सप्तमी विभक्तेः एकवचनान्तं भवति तत्र आं व्याख्यातकृते श्वी इति अनयोः समाहारद्वन्द्वात् पञ्चमी अस्तु नेड् वशीकृति इत्यतः नेड् इत्यनुवर्तते तदाह किमाह आम् श्वयतेरिति मूले सूत्रार्थः द्रष्टव्यः श्वयतेः ईदितश्च नाम श्वीयः धातुः सः अपि च ईदितयः धातुः ईदितधातुः अस्माकं पुरतः उपस्थितः वर्तते खलु कः उन्दी इति श्वयतेः ईदितश्च निष्ठायाः इणन इडागमः न भवति इति सम्यक् तर्हि उन्दी उन्द् इति अवशिष्यते तस्मात् क्तप्रत्ययः नुदविदोन्द् त्राघ्राह्रिभ्यो नतरस्यामित्यनेन विकल्पेन निष्ठात्तकारस्य नकारः अपि च अनिदितां हल उपधाय हक् इत्यनेन धातोः नकारस्यापि लोपः अवगन्तव्यः उदत्त उन्न उन्न विभक्तिकार्य उन्नः इति रूपं भवति नत्वाभावपक्षे तु उत्तः धातोः दकारस्य चर्त्वद्वारा तत्त्वम् अर्थात् तकारादेशो भवति इति भावः एवं खलु ततः त्राणः त्रातः नुदविन्द इत्यत्र अग्रिमः धातुः कः अस्ति त्राणः इत्यस्ति खलु कः धातुः अत्र इति त्रयं पालने आदेश उपदेशेन आत्वं भवति सम्यक् संयोगादेरातो धातुर्णपतः इत्यनेन नित्यतया नत्वं प्राप्तमासीत् परन्तु प्रकृतसूत्रेण विकल्पेन नत्वं क्रियते सम्यक् त्राण त्रात नत्वपक्षे अट्कुवाङ्मम् इत्यनेन णत्वम् अवगन्तव्यम् अग्रे घ्रा इति पठितम् अस्ति घ्रा गन्धोपादाने इति धातुः अत्र ग्राह्यः एवं खलु तत्र नाम घ्रा गन्धोपादाने धातुः अस्ति खलु तस्य स्थाने जिघ्रादेश पाघ्रात्मा इत्यनेन भवति परन्तु अत्र जिघ्रादेशप्रसङ्गः नास्ति प्रकृते तत्प्रत्यये परतः विकल्पेन नत्वं नत्वपक्षेण त्वं घ्राणः घ्रातः इति भवति ह्रीधातोः कथ्यते ह्रीणः ह्रीतः कः धातुः ह्रीलज्जायां तत्प्रत्यये परतः तत्र तकारस्य नत्वं णत्वञ्च ह्रीणः नत्वाभावपक्षे तु क्तान्ततया ह्रीतः इत्येव तत्र प्रयोगः भवति समीचीनम् इति कश्चन विशेषः नुदविद इत्यादिसूत्रगतः भवति इदानीं
नत्वनिषेधप्रपञ्चं प्रविशति ग्रन्थकारः। तत्र सूत्रम् अग्रिमं पठनीयं वर्तते। व्याख्याता इङ्गितं करोति नध्याख्या नध्याख्या मूले पश्यामश्चेत् नध्याख्या ब्रूर्मूर्च्छिमदाम् इत्यस्ति। सूत्रे न इति प्रथमं पदं भवति अव्ययभूतं। ततः ध्याख्या ब्रूर्मूर्च्छिमदाम् इति षष्ठ्यन्तं षष्ठीविभक्तेः बहुवचनान्तं भवति। विग्रहः तु ध्याश्च ख्याश्च प्रूच मूर्च्छिश्च मद् च ध्याख्या प्रूमूर्च्छिमदः तेषां ध्याख्या प्रूमूर्च्छिमदाम् इति। सम्यक्। प्रकृते व्याख्याता कहते पञ्चम्यर्थे षष्ठी व्यत्ययेन तदाह एभ्य इति मूले सूत्रार्थः एभ्यः निष्ठा तस्य नत्वं न। निषेधः उक्तः नाम प्राप्यमाणः अस्ति, नत्वं प्राप्यमाणम् अस्ति, अतः नत्वं न। क्रमशः पश्यामः, ज्ञातं भविष्यति। ध्यात इति ध्यै चिन्तायाम् इत्येतस्य इदम् उदाहरणं। व्याख्यातः ध्यै धातोक्तः आदेशः इति आत्वम् अत्र संयोगादेरातो धातोर्यण्वतः इति प्राप्तं न तत् ध्यातः इत्येव भवति। ध्यानम् इति तु लुडन्तम्। अग्रे ख्यात इति तत्र चक्षिङ् धातोः ख्यायादेशः भवति खलु, तद्विषये तद्व्याख्यातः ख्यायादेशपक्षे यण्वत्वात् संयोगादेरातो धातोर्यण्वतः इति प्राप्तन्नत्वं न। क्षादेशस्य शस्य यत्वे तु यस्य णत्वप्रकरणगतस्य असिद्धत्वात् यण्वत्वाभावात् संयोगादेरातः इति नत्वस्य न प्रसक्तिः। स्वतः सिद्धख्याधातोस्तु आर्धधातुके प्रयोगः नास्त्येव इति ख्याग्रहणं व्यर्थमेव। ख्याग्रहणमत्र प्रत्याख्यातं वर्तते एवं खलु। ख्या इति पृथक्तयापि धातुः अस्ति खलु, तस्य तु आर्धधातुके प्रयोगः नास्ति इति उच्यते। क्तप्रत्ययस्य आर्धधातुकत्वमस्ति खलु। क्षादेशपक्षे तु उक्तमेव खलु, नाम शस्य यत्वे तु नाम क्षादेशस्य शस्य यत्वे तु णत्वप्रकरणगतस्य असिद्धत्वात् तस्य णत्वप्रकरणस्थत्वं भवति। तत्सर्वं पूर्वं पठितमस्ति अस्माभिः। यण्वत्वाभावात् संयोगादेरादिति नत्वस्य प्रसक्तिरेव न भवति, अतः ख्याग्रहणं न कर्तव्यम् इति प्रत्याख्यानमत्र दृश्यते। भाष्यादिषु स्यात् कदाचित् इदं प्रत्याख्यानं, तर्हि तद् द्रष्टव्यं। तत्र भाष्ये इदं सूत्रं व्याख्यातं वा न वा इत्यपि द्रष्टव्यम्। अस्तु। पूर्त इति मूले अस्ति। पूर्तः व्याख्यातः कथयति प्रुर्धातोः क्तः शुकः इति नेट् उदोष्ठ्यपूर्वसित्युत्वं रपरत्वं। पूर्त कथयति इह हृदाभ्यां निष्ठातो पूर्वसिद्धः इति प्राक्तन्नत्वं न। मूर्च्छाधातोः क्ते मूर्च्छिति इकानिर्देशः अस्ति खलु सूत्रे, तद्विषये कथयति अधुना। मूर्च्छाधातोः क्ते आह राल्लोप इति मूर्च्छ त चकारस्य लोपः कथयति छस्य लोप इति भावः। मूर्त कथयति आदितश्च इति नेट् छलोपे हृदाभ्यां निष्ठातो नः पूर्वसिद्धः इति प्राप्तं नत्वं न। सम्यक्। हलिच इति दीर्घः, अतः मूर्तः इति प्रयोगः सिद्धः भवति। अग्रे कः मद् धातुः अस्ति खलु, अन्तिमः व्याख्यातः मत् इति कथयति मदीहर्षग्लेपनयोः अस्मात् क्तः शीतो निष्ठायामिति नेट्। सम्यक्। अत्र हृदाभ्याम् इति प्राप्तं नत्वं न, अतः मत्तः इति भवति। मदीहर्षग्लेपनयोः। सम्यक्।
इति एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः। तत्र व्याख्याता कथयन् अस्ति। आम्, वित्तो भोग, मूले पश्यामश्चेत् सूत्रं दृश्यते, वित्तो भोगप्रत्यययोः इति। निपातनमेव अत्रापि वर्तते। वित्तः इति प्रथमान्तं पदं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। भोगप्रत्ययः भोगप्रत्ययः क्षन्तव्यः, भोगप्रत्यययोः, एतत्तु सप्तमीविभक्तेः द्विवचनान्तं भवति। भोगश्च प्रत्ययश्च भोगप्रत्ययौ तयोः, भोगप्रत्यययोः। एवं खलु व्याख्याता कथयति भुज्यते इति भोगः, भोग्यं, प्रतीयते इति प्रत्ययः, प्रख्यातः, नाम प्रत्ययः प्रतीयते इति प्रख्यातः वर्तते। कथयति अग्रे कथयति अत्र विन्दतेरेव ग्रहणं, विन्दतेः नाम रौदहादिकस्यैव ग्रहणमिति भाष्ये स्पष्टम्। अस्तु, भाष्ये सत्यं, भाष्ये स्पष्टं चेत् भाष्ये इदं सूत्रं व्याख्यातम् इति भावः। अस्तु, तदाह विन्दतेरिति मूले पश्यन्तु, विन्दतेः निष्ठान्तस्य निपातोऽयं भोग्ये प्रतीते चार्थे, किं वित्तः इति व्याख्याते। निपातोऽयं नुदिविदोन्द इति प्राप्तस्य पाक्षिकनत्वस्य अभावनिपातनमित्यर्थः। सम्यक्, तस्य भोगप्रत्यययोः कदापि नत्वं नेत्यर्थः। प्रतीते प्रख्याते इत्यर्थः। प्रतीतं नाम प्रख्यातं, मूले उक्तं खलु। भोग्ये प्रतीते च, प्रतीतार्थः प्रत्ययशब्दद्वारा लभ्यते, भोगद्वारा भोग्यार्थः लभ्यते। एवं खलु। वित्तं धनं भोग्यार्थः अत्र वर्तते। वित्तः पुरुषः, व्याख्यातः प्रख्यात् इत्यर्थः। तेन वित्तश्चुञ्चुपचणपौ इत्यत्रापि वित्तः अर्थात् प्रख्यातः इति पठितं खलु। तत्र एवं प्रख्यातार्थः गम्यते। एवं खलु। विन्न इति मूले द्रष्टव्यम्। अनयोः किं नाम एतौ अर्थौ यदि न भवतः तदा तु विन्नः इति भवति। लब्धश्चोरादिः इत्यर्थः, चोरः विन्नः इति। अथवा पदार्थान्तरमपि यत्र भोग्यार्थः प्रख्यातार्थो वा न भवति तत्र चोरादिरिक्तस्थलेपि प्रयोगः कर्तुं शक्यते। एवं खलु। भोगप्रत्यययोः अर्थयोस्तु वित्तः इत्येव, नाम नत्वाभाव एव इति भावः, यः नुदविदोन्दित्यनेन प्राप्तः। समीचीनम्। अग्रे गच्छति। अत्र यस्य विभाषा इति इणनिषेधम् उपपादयति। विभाषागमेति, विभाषागमहनजनखनकसां लोपः इत्यनै इत्येव खलु। विभाषागमहन विषविदाम् इति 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 विभाषागमहन विदविषाम्, एवं खलु, मूले उक्तं खलु। इति क्वसौ वेट्त्वात् इह नेटकेन यस्य विभाषा इत्यनेन इति भावः। क्वचित् वेट्कत्वं प्रतिपादनीयं खलु। यदि तप्रत्यये परतः इडभावः यस्य विभाषा इत्यनेन वक्तव्यः, तद्वेटकत्वम् एतेन उच्यमानं वर्तते। इदं तु सूत्रमग्रे पठिष्यते। किं विभाषागमहनविदविषाम्, एवं खलु। तत्र एतद् अस्य सूत्रस्य नाम साप्तमिकमिदं सूत्रं भवति। गमहनविदविष इत्येतेषां धातूनां वसौ उक्तवानेव खलु, व्याख्यात्रापि उक्तं खलु।
भिन्न इति यस्य विभाषा इति विभाषागमे इति तत् मूले एव उक्तमस्ति खलु इति क्वसौ वेट्त्वात् नेह नाम क्वसु प्रत्यये परतः एतेषां वेट्कत्वं भवति वेट्त्वं भवति इति भावः अतः यस्य विभाषा इति प्रवर्तते कृत्वा इट् अत्र न भवति सम्यक् क्व विन्नः इत्यत्र इति भावः वित्तः इत्यत्र तु न भवत्येव तस्य निपातनं साक्षादेव कृतमस्ति सम्यक् व्याख्याता अग्रे एकाचिति निषेधः च इत्यपि बोध्यम् एकाचिति निषेधः च नाम एकाच उपदेशेऽनुदात्तात् इति वा विद् इति धातुः तु एकाचैव वर्तते खलु एकाच उपदेशेऽनुदात्तात् अतः सः अपि अत्र निषेधः भवति वा इत्यपि एतद् कथेनस्ति इत्यपि नाम एतदपि बोध्यम् अतः तत्सूत्रमपि अत्र विचारणीयम् अस्तु अग्रे अग्रिमं सूत्रम् इदानीं पठ्यते भित्तं शकलम् इत्यस्ति भित्तम् इति प्रथमान्तं शकलम् इत्यपि प्रथमान्तं भवति व्याख्याता कथयति शकले वाच्ये भिदेः क्तस्य नत्वाभावः निपात्यते केन प्राप्यते नत्वं हृदाभ्यां निष्ठातो नः पूर्वसितः कथयति शकलत्वजातिविशिष्टे अवयवार्थम् अनपेक्ष्य रूढोऽयं कः अयं शब्दः अयं कः भित्तशब्दः ततश्च भित्तशकलयोः पर्यायत्वान्न सह प्रयोगः एवं खलु भिदिक्रियाविवक्षायां तु भित्तं भिन्नम् इति भवति इति भाष्ये स्पष्टं तत्र तु विकल्पेन नत्वचर्चा भाष्ये कृता वर्तते परन्तु शकलं चेत् तर्हि तु भित्तम् इत्येव भवति इति भावः भिन्नम् अन्यत् भिन्नं तु अन्यद् भवति तत्र तु हृदाभ्याम् इत्यनेन नत्वं भवति एव शकलार्थे चेत् तर्हि तु भित्तम् इति भवति इति भावः इति एतावान् विशेषः अस्मिन् सूत्रे भवति अग्रे सूत्रम् ऋणमाधवर्ण्ये ऋणम् इति प्रथमान्तम् आधमर्ण्ये इति सप्तम्यन्तम् सम्यक् अधमर्णस्य कर्म व्याख्याता कथ्यते अधमर्णस्य कर्म अधमं ऋणं यस्य अथवा अधमर्णः तस्य कर्म आधमर्ण्यम् एवं खलु अग्रे कथयति आधमर्ण्यव्यवहारे इति मूले पश्यन्तु किमुक्तं ऋधातोः क्ते तकारस्य नत्वं निपात्यते नाम नत्वं न प्राप्तं भवति निपात्यते आधमर्ण्यव्यवहारे कथयति व्याख्याता स च अन्यदीयं द्रव्यं गृहीतं यथा कालेन यत्यावृद्ध्या प्रतिदीयते इति संविद्रूपः तस्मिन् विषये इत्यर्थः अयं शब्दः निपात्यते ऋतमन्यत् इति नाम आधमर्ण्यार्थः यदि न भवति तदा तु निष्ठातकारस्य नत्वं न भवति तत्र तु सः तकारः तथैव तिष्ठति इति भावः मूले उक्तं खलु ऋतम् अन्यत् व्याख्याता स्पष्टं करोति सत्यम् इत्यर्थः उच्यते खलु ऋतं वदिष्यामि सत्यं वदिष्यामि तत्र ऋतम् इत्येतस्य सत्यम् इत्यर्थो भवति इति भावः एवं खलु इति एतत् सूत्रगतः विशेषः भवति अग्रे सूत्रं भवति स्फायः स्फीनिष्ठायां स्फायः इति पञ्चम्यन्तं स्फी इति प्रथमान्तं लुप्तप्रथमान्तं निष्ठायाम् इति सप्तम्यन्तं सम्यक् साक्षात् अग्रिममेव सूत्रं व्याख्याता कथयति स्फायी वृद्धौ अस्य स्फीभावः स्यात् निष्ठायां परत इत्यर्थः स्फीतः स्फायी धातोः क्तप्रत्ययपरतः स्फी इति आदेशः स्फीत स्फीतः इति वृद्धः इति अर्थः भवति सम्यक् इति
एतावांश्च विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अग्रिमपाठे वयं पठिष्यामः। अद्यतनपाठं तावत् अत्रैव वयम् उपसंहरामः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैरुण्णैर्महर्षिभिरहरिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्ययाः अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च पूर्वकृदन्तप्रकरणस्यास्य अस्माकं क्रमे एषः 22 पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।